कथं पठति मम पुत्रः सम्यक् एव पठति अहं तु तं पाठयामि स्वयमेव पठति अहो भाग्यशालिनी भवति मम पुत्रौ तु न पठतः एव निरन्तरं क्रीडतः अहं तु दिने न भवामि तयोः पाठने मम समयोऽपि नास्ति ह्यः तयोः शिक्षिका भवताम पुत्रौ अध्ययने रुचिम् न दर्शयतः गृहे भवन्तः एतद्विषये समुचितम् चिन्तयन्तु पठने रुचिम् तयोः उत्पादयन्तु इति पत्रम् प्रेषितवती किम् करोमि

सूचयिष्यामि धन्यवादः अहम् मम पुत्रयोः पठनविषये निश्चिन्ता भविष्यामि